ॐ पितृभ्यो नमः। ॐ सोमाय नमः। ॐ अग्निस्वातेभ्यः नमः। ॐ बाहर्षदेभ्यः नमः। ॐ अर्चिस्तेभ्यो नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्पितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थलीनिवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानिनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युजयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांशसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपरस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अप्यतरक्षकाय नमः। ॐ ग्रहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धनाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ स्वधादेव्यै नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ पितृभ्यो नमः। ॐ सोमाय नमः। ॐ अग्निस्वातेभ्यः नमः। ॐ बाहर्षदेभ्यः नमः। ॐ अर्चिस्तेभ्यो नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्पितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थलीनिवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानिनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युजयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांशसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपरस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अप्यतरक्षकाय नमः। ॐ ग्रहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धनाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ स्वधादेव्यै नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ पितृभ्यो नमः। ॐ सोमाय नमः। ॐ अग्निस्वातेभ्यः नमः। ॐ बाहर्षदेभ्यः नमः। ॐ अर्चिस्तेभ्यो नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्पितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थलीनिवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानिनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युजयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांशसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपरस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अप्यतरक्षकाय नमः। ॐ ग्रहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धनाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ स्वधादेव्यै नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ पितृभ्यो नमः। ॐ सोमाय नमः। ॐ अग्निस्वातेभ्यः नमः। ॐ बाहर्षदेभ्यः नमः। ॐ अर्चिस्तेभ्यो नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्पितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थलीनिवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानिनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युजयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गद्वारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांशसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपरस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अप्यतरक्षकाय नमः। ॐ ग्रहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धनाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ स्वधादेव्यै नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ पितृभ्यो नमः। ॐ सोमाय नमः। ॐ अग्निस्वातेभ्यः नमः। ॐ बाहर्षदेभ्यः नमः। ॐ अर्चिस्तेभ्यो नमः। ॐ हविर्भुजेभ्यः नमः। ॐ अग्निस्वात्पितृदेवाय नमः। ॐ वसुभ्यः नमः। ॐ रुद्राय नमः। ॐ आदित्याय नमः। ॐ ब्रह्मर्षिभ्यः नमः। ॐ देवर्षिभ्यः नमः। ॐ श्राद्धप्रियाय नमः। ॐ स्वधाकारिणे नमः। ॐ दत्तात्रेयाय नमः। ॐ यमाय नमः। ॐ धर्मराजाय नमः। ॐ वरुणाय नमः। ॐ कुशस्थलीनिवासिने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। ॐ सुप्रीताय नमः। ॐ भक्तवत्सलाय नमः। ॐ धर्माय नमः। ॐ श्रद्धायै नमः। ॐ स्वधायै नमः। ॐ प्रेतनाशाय नमः। ॐ भूतशान्तिकराय नमः। ॐ कुलवत्सलाय नमः। ॐ दयालवे नमः। ॐ अनुकम्पाय नमः। ॐ महायशसे नमः। ॐ महाशक्तये नमः। ॐ अनन्तवीर्याय नमः। ॐ महादेवाय नमः। ॐ भूतभावनाय नमः। ॐ पितृमोक्षप्रदाय नमः। ॐ दोषनाशाय नमः। ॐ भयहराय नमः। ॐ भक्तरक्षकाय नमः। ॐ श्राद्धप्रियाय नमः। ॐ फलप्रदाय नमः। ॐ नमस्तेभ्यः नमः। ॐ सर्वेशाय नमः। ॐ नित्यशान्तिदाय नमः। ॐ पुरातनाय नमः। ॐ कल्पान्ताय नमः। ॐ सच्चिदानन्दमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ स्तवप्रियाय नमः। ॐ श्राद्धकर्ता प्रेमप्रियाय नमः। ॐ आप्तवाच्याय नमः। ॐ सत्यानन्दाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महापुरुषाय नमः। ॐ ज्ञानिनां वन्द्याय नमः। ॐ विश्वात्मने नमः। ॐ सर्वगम्याय नमः। ॐ कल्याणाय नमः। ॐ मृत्युजयाय नमः। ॐ सोमप्रियाय नमः। ॐ स्वर्गदारप्रदर्शकाय नमः। ॐ भूतभावनाय नमः। ॐ चतुर्वेदिभ्यः नमः। ॐ अनुकम्पिताय नमः। ॐ महाधर्माय नमः। ॐ सच्चित्सुखाय नमः। ॐ लीलामयाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ स्नेहवत्सलाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ श्रद्धालुभ्यः नमः। ॐ पितामहाय नमः। ॐ स्वस्तिकाय नमः। ॐ सोमवांशसम्भूताय नमः। ॐ योगेशाय नमः। ॐ श्रुतिसङ्ग्रहाय नमः। ॐ ऋषिगणाय नमः। ॐ देवगणाय नमः। ॐ अपरस्मारनाशनाय नमः। ॐ ज्ञानप्रदाय नमः। ॐ सौम्याय नमः। ॐ त्रैलोक्यगुरवे नमः। ॐ अग्निहोत्रप्रियाय नमः। ॐ आहुतिस्वीकारकाय नमः। ॐ यज्ञसिद्धिकराय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ उपासकप्रियाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ अप्यतरक्षकाय नमः। ॐ ग्रहशान्तिप्रदाय नमः। ॐ स्वर्गदाता नमः। ॐ पुण्यदायकाय नमः। ॐ अमृत्युहराय नमः। ॐ रोगनाशकाय नमः। ॐ सन्ततिकराय नमः। ॐ धनदायकाय नमः। ॐ आत्मबन्धनाय नमः। ॐ आचार्याय नमः। ॐ पुण्यवृद्धिकराय नमः। ॐ सत्सङ्गप्रियाय नमः। ॐ अमृतात्मने नमः। ॐ ब्रह्मरूपाय नमः। ॐ देवानां नमस्कृताय नमः। ॐ ब्रह्मलोकाय नमः। ॐ स्वधादेव्यै नमः। ॐ सर्वेभ्यो पितृभ्यो नमः।